हाँ, प्रार्थनां करोतु कृपया। शैलजा भगिनी कृपया करोतु भगिनी। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः। तर्हि कारकम् इत्यस्य विषयस्य अस्माकं पठनं प्रचलन् अस्ति। तत्र गतकक्षायां चतुर्थी विभक्तिः इत्यस्य अध्यायस्य समाप्तिः जाता इति मम स्मरणम्। सत्यं खलु? तस्मात् अग्रे सरेम। तस्मात् पूर्वं प्रश्नाः सन्ति चेत् चर्चयितुं शक्नुमः। अस्तु, तर्हि स्क्रीन् शेर् करोमि अत्र। दृश्यते वा स्क्रीन्? आम्। अस्तु, तर्हि अत्र एकनिमिषम्। द्वितीया। बहु किञ्चित् समापितम् अस्माभिः। उत्तमम्। हा, तर्हि पञ्चमी विभक्तिः इत्यत्र आरभ्य अग्रे सरेम। व्यू कण्टिन्यूस् स्क्रोल् इति। हा, शैलजा भगिनी's preference. आमामाम्। अस्तु, महोदय पठतु। युबि महोदय एव पञ्चमी आम्। विभक्तिः। आम्। आम्। पंचमी विभक्तिः कारक पंचमी उपपद पंचमी चेति पंचमी द्विविधा। यत् अपादानं भवति तस्मात् अपादानात् पंचमी भवति। अपादाने पंचमी विधायकं सूत्रम् एकमेव अपादाने पंचमी। द्वितीय अध्याये द्वितीय पादे अष्टादश इति सूत्रम्। अपादान संज्ञा विधायक सूत्राणि बहूनि सन्ति। उपपद पंचमी विधायकानि सूत्राणि अपि सन्ति अनेकानि। कर्म प्रवचनीय संज्ञां पुरस्कृत्य पंचमी विधायके द्वे सूत्रे स्तः। तर्हि अर्थः कः? अर्थ परिच्छेदस्ति कारक पंचमी उपपद पंचमी इति द्विविधा पंचमी अस्ति। यदा अपादानं भवति तदा अपादानात् पंचमी एव विभक्ति भवति। अत्र उक्तं पंचमी विधायक सूत्राणि बहूनि सन्ति। न अपादानसंज्ञाविधायकसूत्राणि बहूनि। पञ्चमी विधायकं सूत्रम् एकमेव। पञ्चमी विधायकं सूत्रम् एकमेव इत्येव वाक्यं खलु? अपादानसंज्ञाविधायकसूत्राणि बहूनि। बहूनि सूत्राणि सन्ति यैः पदानाम् संज्ञा भवितुम् अर्हति। तस्मात् परं तदनन्तरं तस्य अपादानसंज्ञकपदस्य पञ्चमी विभक्ति एकेन सूत्रेण एव। तत् सूत्रमस्ति अपादाने पञ्चमी।
इति। अस्तु, एकमेव सूत्रम् अस्ति अपादाने पञ्चमी, परन्तु अपादान विषये बहूनि सूत्राणि सन्ति। एवं च उपपद पञ्चमी विधायक विषये बहूनि सूत्राणि सन्ति। एवम् उक्तम् अत्र। उत्तमं, बहु उत्तमं निरूपणं। तर्हि अन्यासां विभक्तीनां विषये अपि पैटर्न् समानमेव अस्ति खलु? चतुर्थी एव सत्यं सत्यं। प्रायः सर्वत्र विभक्तिविधायकसूत्रम् एकमेव, कारकविधायकसूत्राणि उपपदविधायकसूत्राणि बहूनि। यथा कर्मणि द्वितीया इति एकमेव सूत्रम्, तेन सूत्रेण पदस्य द्वितीया विभक्तिः भवति। किन्तु कदा कस्य पदस्य कर्म कारकसंज्ञा भवति तस्य विषये बहूनि सूत्राणि सन्ति। यथा उदाहरणार्थं किमस्ति, कर्तुरीप्सिततमं कर्म इत्यत्र आरभ्य सूत्राणि सन्ति। तथा एव अन्यासां विभक्तीनां विषये अपि सादृश्यं दृश्यते, समानता दृश्यते। सत्यं? सत्यम्। अस्तु, तर्हि सर्वे विषये सम्प्रदान विषये बहूनि सूत्राणि सन्ति, परन्तु कारकं सूत्रं तु एकमेव। न न न न, विभक्तिविधायकसूत्रं प्रायः एकमेव। विभक्तिविधायकसूत्रम् एकमेव, कारकविधायकसूत्राणि बहूनि भवितुम् अर्हति। अत्र पश्यन्तु, अपादानकारकम्, यथा द्वितीयायाः एव उदाहरणं दृष्ट्वा चर्चयिष्यामः। तर्हि कर्मणि द्वितीया इति सूत्रं विभक्तिविधायकसूत्रं वा कारकविधायकं सूत्रं? न, कर्मणि द्वितीया सूत्रं किं वदति? यदा कर्मकारकसंज्ञा भवति तदा तस्य पदस्य द्वितीया विभक्तिः भवतु इति। अत्र विधानं कस्य अस्ति? नियमः, कः नियमः सूचितः अनेन सूत्रेण? कदा द्वितीया भवति इति खलु? कर्मणि द्वितीया अनेन सूत्रेण कदा कर्मसंज्ञा इति निर्दिष्टम् अस्ति वा कदा द्वितीया विभक्तिः भवेत् इति निर्दिष्टम् अस्ति? एकवारं द्रक्ष्यामः। अत्र भ्रमः भवितुम् अर्हति, चर्चयिष्यामः। एते सर्वे सूक्ष्मविषयाः खलु? एवमेव अहं चिन्तयामि, कर्मणि द्वितीया एवम् एतत्तु एकं सूत्रम् अस्ति, रैट्? कर्मणि द्वितीया इति एकं सूत्रम् अत्रैव लिखितवान्, तदेव इदं सूत्रं कारकविधायकं, क्षम्यताम्, उत विभक्तिविधायकम् इति मम प्रश्नः। प्रश्नः स्पष्टः वा? एतत् सूत्रं, प्रश्नः अस्ति, इदं सूत्रं कारकविधायकम् उत विभक्तिविधायकम्? ऑप्शन्स् अस्ति, नन् आफ् द अबव, बोत् आफ् द अबव, किञ्चित् भवितुम् अर्हति। केवल विभक्तिविधायकम्। कथं, किमर्थं तथा वदति भवान्? निरूपयतु, किमर्थम् एतत् सूत्रं विभक्तिविधायकम्? It only tells you about the vibhakti. अत्र पदद्वयमस्ति खलु, कर्म इत्यपि उक्तं, द्वितीया इत्यपि उक्तं। कर्म इति कारकं, द्वितीया इति विभक्तिः। सूत्रे तु द्वे पदे, ताभ्यां किं कृतम्? अत्र कर्मकारकस्य अपि उल्लेखः, रेफरेन्स् अस्ति, द्वितीया विभक्तेः अपि उल्लेखः, रेफरेन्स् अस्ति।
तर्हि विधायकम् इत्यस्य कः अर्थः? विधायक इट इज प्रोसेस नियमनं नियम विधिः इति श्रुतं खलु, विधिः विधि विधानम् इत्युक्ते स्टेट्मेंट्, नियमनं स्टेट्मेंट्, विधिः इत्युक्ते किञ्चित् कर्तव्यं कर्तव्य। तथा। तर्हि अत्र कस्य विधिः कस्य नियमनं भवति इति प्रश्नः। तत् अतः इदानीं वदतु। अत्र यदा कर्म अस्ति, कर्मणि प्रयोगे अथवा यत्र कर्मस्य अन्वेति क्रियया सह उत्तमम्, तत्र द्वितीय सत्यं। तर्हि कर्मकारकसंज्ञायां तस्य पदस्य द्वितीया विभक्तिः भवतु इति विधानमत्र। तर्हि व्हाट यू कॉल प्रीकण्डीशन् किमस्ति अस्य सूत्रस्य? अस्य सूत्रस्य प्रीकण्डीशन् किमस्ति? कस्यचित् पदस्य कर्मकारकसंज्ञा निश्चिता। तदनन्तरम् एतत् सूत्रं वदति इदानीं तस्य पदस्य द्वितीया विभक्तिः भवतु इति। सत्यं? तर्हि अनेन सूत्रेण विभक्तिः का भवेत् इति विहितं। तस्मात् कारणात् इदं सूत्रं विभक्तिविधायकं न तु कारकविधायकम्। तर्हि एतादृशानि सूत्राणि बहूनि न सन्ति। विभक्तिविधायकसूत्राणि अल्पानि च, अल्पानि एव, किन्तु कारकविधायकसूत्राणि बहूनि सन्ति। यथा ईप्सिततमं कर्म, अनिप्सितञ्च, एतादृशानि सूत्राणि कारकविधायकसूत्राणि। तदनन्तरं कर्मणि द्वितीया इति एकमेव सूत्रं तस्य पदस्य द्वितीया भवतु इति वदति। परन्तु महोदय तृतीया चतुर्थी पंचमी in all of those केवल एक अथवा द्वे सूत्रौ सन्ति। अत्र चतुर्थी कदा भवति? सम्प्रदाने इति एकमेव सूत्रमस्ति। एकमेव विभक्तिविधायकसूत्रं। कर्तृकरणयोः तृतीया इति अस्ति खलु, कर्तृकरणयोः तृतीया इति सूत्रं, तृतीया विधायक विभक्तिविधायक। चतुर्थी सम्प्रदाने, अत्र किम् उक्तमस्ति? अपादाने पंचमी। So, Mahoday, if we want to ask, I will ask in English. So there is only one way. There are many ways to prove that this is a karaka. There's one way to prove that this karaka fits in Panchami or Chaturthi or Tritiya or Dvitiya, right? That is why कर्मणि द्वितीया विभक्ति विधायक सूत्राणि एकमेव अस्ति, परन्तु तत्र अपादान संज्ञा विधायक वा संप्रदाय बहूनि सन्ति। सत्यं। That was my point. That संप्रदान विषये बहूनि सूत्राणि सन्ति, परन्तु चतुर्थी संप्रदाने एकमेव सूत्रम् and it's done. एकनिमिषं। संप्रदानं चतुर्थी विभक्तिः एते भिन्नो विषयो खलु। अत्र सम्प्रदानं किमस्ति? क्षम्यताम्, अत्र न लिखामि, अत्र लिखामि। सम्प्रदानं किमस्ति? सम्प्रदानम् इति कारकम् अस्ति वा विभक्ति अस्ति? कारकम्। चतुर्थी किमस्ति? कारकम् अस्ति वा विभक्ति अस्ति? विभक्ति। उत्तमम्, उत्तमम्। तर्हि सम्प्रदानं चतुर्थी इति किमपि नास्ति। सम्प्रदानम् इति कारकं, चतुर्थी इति विभक्तिः। कदा कस्य पदस्य सम्प्रदानसंज्ञा भवति इत्यस्य विषये कारकविधायकसूत्राणि।
तैः सूत्रैः चतुर्थी विषये किमपि उक्तं नास्ति, केवलं कस्य कारकसंज्ञा चतुर्थी सम्प्रदान भवतु वा अन्यत् किमपि कारकं भवतु। तदनन्तरं विभक्तिविषये द्विप्रकाराः खलु, कारकविभक्तिः उपपदविभक्तिः इति। अत्र अस्माकं विषयः अस्ति कारकविभक्तिः, तथा उपपदविभक्तिविषये चर्चयितुं शक्नुमः, किन्तु अत्र तस्य नास्ति कश्चन सम्बन्धः। सत्यं? स्पष्टं? धन्यवाद क्लियर। तर्हि एतानि सूत्राणि विभक्तिविधायक, बहु उत्तमं, विभक्तिविधायकसूत्राणि। प्रायः प्रत्येकविभक्तिविषये एकमेव सूत्रं। प्रायः इति किमर्थम् उक्तवान् इत्युक्ते स्पष्टतया पुनः अन्वेष्टव्यं तथैव अस्ति वा न वा इति। तर्हि प्रायः द्वितीया तृतीया सम्प्रदाने चतुर्थी पञ्चमी विषये तु अत्रैव उल्लिखितमस्ति। अन्यासां विभक्तीनां विषये कः किञ्चित् व्युत्पन्नमस्ति वा न वा इति द्रष्टव्यम्। अति सुन्दर महोदय, धन्यवादः। एतादृशः प्रश्नः भवतु, प्रश्नः अवश्यं यदा भवति तदा एव स्पष्टता जायते खलु, भ्रमः नास्ति। डिस्प्लेस् इग्नोरेन्स्, सो अफ्रेड टु। न, इग्नोरेन्स् इति किमपि नास्ति। वयं सर्वे ज्ञानिनः, मूलतः अज्ञानम् आवरणमेव अस्ति। आवरणस्य निराकरणम् इत्येव अस्माकं प्रयत्नः खलु, तदेव वेदान्तः वदति। अस्तु, अन्यः प्रश्नः? चतुर्थी सम्प्रदाने किमर्थं the order is like reversed? सर्वाणि विभक्ति is at the end except for चतुर्थी सम्प्रदाने। सम्प्रदाने चतुर्थी लिखितुं शक्नोमि वा? न, सूत्रे तु यथा लिखितं तथैव अस्माभिः वक्तव्यं। किमर्थं महर्षि पाणिनिः तस्मिन् दिने एतादृशः क्रमः चितवान् इति प्रश्नः उत्तमः। अस्ति वा किञ्चित् तस्य विषये द्रक्ष्यामः। तत्र अनुवृत्तिविषये किञ्चित् अस्ति वा न वा इति न जाने। चतुर्थी सम्प्रदाने अस्माभिः किं लिखितं? तथैव अत्र अनभिते एव इत्यस्यैव अधिकारः। अर्थविषये उत्तमः प्रश्नः महोदय, किमर्थम् एतादृशः क्रमः इति न जानामि। प्रायः तस्मिन् दिने सः किं चिन्तितवान् न जाने। किन्तु संस्कृतभाषायां क्रमभेदेन अर्थभेदः तु न जायते खलु। सम्प्रदाने इति सप्तमी, तस्य पदस्य आयोजनं पूर्वं भवतु वा उत्तरं भवतु। सम्प्रदाने सप्तमी अस्ति इत्यस्मात् सप्तम्यन्तं पदं, तस्मात् कारणात् तस्य अर्थः अपि समानमेव। सरेम अग्रे। तर्हि शैलजा महोदय पठतु। कारकपञ्चमी वृक्षात् पर्णं पतति। अन्ये ये न वदन्ति कृपया म्यूट् मध्ये एव तिष्ठन्तु। ध्रुवमपाये पादानं विश्लेषे साध्ये अवधिभूतं कारकम् अपादानं स्यात्। विभागाश्रयोपादानम् इति फलितार्थः। वृक्षात् पर्णं पतति। अत्र पतधातोऽर्थः अधोदेशसंयोगरूपं फलं, तदनुकूलक्रिया च। पतनक्रियाश्रयः पर्णं कर्तुः। विभागाश्रयः वृक्षः। अतो वृक्षोपादानम्। अपादानभूतात् वृक्षात् पञ्चमी, अपादाने पञ्चमी इति सूत्रेण।
सप्तमं पृष्ठं पश्यन्तु। उत्तमम्। कः अर्थः निरूपयतु। अत्र सूत्रे कानि पदानि सन्ति इत्यत्र आरभ्य। ध्रुवमपाये पादानं, ध्रुवम् अपाये अपादानं, विश्लेषसाध्ये अवधिभूतं कारकम् अपादानं स्यात्, विभागाश्रयो पादानमिति फलितार्थः। पदत्रयं वदतु। क्षम्यताम्, अत्र लिखामि एकवारं। तस्य आवश्यकता नास्ति खलु। तर्हि यथा भवती उक्तवती, ध्रुवम् अपाये अपादानम् इति सूत्रम्। अपादानम् इति तु स्पष्टम्। अनेन सूत्रेण अपादानसंज्ञा भवति। अपादानम् इति अत्र पारिभाषिकशब्दः इति चिन्तयन्तु। पारिभाषिकशब्दः इत्युक्ते तस्य कश्चन विशेष अर्थ एव अस्ति। अपादानम् इति कारकसंज्ञा। अपादानं तर्हि ध्रुवम् अपाये इति पदद्वयम्। अपाये इत्युक्ते किम् अत्र? टेकन् फ्रम्, अत्र सेपरेशन् इति। विश्लेषे साध्ये। विश्लेषे साध्ये इत्युक्ते अपाये इत्यस्य समानार्थकः। सामान्यतया सेपरेशन् इति आङ्ग्लभाषायां वदामः तथा। तर्हि तत्र अपाये सति यत् ध्रुवं तत् अपादानम् इति वक्तुं शक्नुमः। यत्र अपायः भवति, विश्लेषः भवति, तत्र तस्मिन् अवसरे यत् ध्रुवं तत् अपादानम्। तर्हि अत्र अग्रे कानि वाक्यानि सन्ति अत्र? अत्र वृक्षः अपादानम्, अत्र वृक्षोपादानम्, अपादानभूतात् वृक्षात् पञ्चमी। उत्तमम्। अपादानभूतात् वृक्षात् पञ्चमी इति अपादाने पञ्चमी अनेन सूत्रेण। किन्तु वृक्षः अपादानभूतः इत्युक्ते वृक्षः अपादानं, वृक्षोपादानं सन्धिविच्छेदः कृत्वा वृक्षः अपादानम् इति अर्थः। अतः वृक्षः अपादानम्। अतः इत्युक्ते कुतः, कस्मात्? तर्हि विभागाश्रयः वृक्षः, अतः वृक्षः अपादानम्। विभागाश्रयः इत्युक्ते ध्रुवम्। विभागाश्रयः इत्युक्ते ध्रुवं। तर्हि अत्र ध्रुवम् इत्यस्य अर्थः साक्षात् अचलः अस्ति इति न। वृक्षः न चलति, एकस्याम् एव भूमौ तिष्ठति सर्वदा, अतः वृक्षः ध्रुवम् इति न। किन्तु अत्र विभागाश्रयः। अन्यत् उदाहरणं भवितुम् अर्हति खलु। अश्वात् सैनिकः पतति। अश्वः गच्छन् अस्ति, तस्मात् गच्छतः अश्वात् सैनिकः पतति। तत्र अश्वः ध्रुवम् इति अस्ति वा न वा? चलति, अश्वः चलति तत्र। सत्यं। तर्हि ध्रुवः इत्युक्ते लौकिकभाषायां यथा ध्रुवम् इत्युक्ते अचलं, न चलति, अचलः, तथा न। अत्र विभागाश्रयः ध्रुवम् इति अर्थः अत्र। तस्मात् कारणात् यत्र विश्लेषे साध्ये अपाये, अवधिभूतं ध्रुवम्, अपादानं कारकम् इति प्रत्येकस्य पदस्य विषये अत्र निरूपणं दृश्यते खलु। तर्हि अवधिभूतम् इत्युक्ते विभागस्य आश्रयः। अवधिभूतम् इत्युक्ते सराउण्डिङ्ग्। अवधि इत्यस्य अर्थः नेबर्हुड्, सराउण्डिङ्ग्, आश्रयः, तथा। स्पष्टम्? एतत्तु पतनक्रियाश्रयः पर्णः कर्तुः तत्र।
सत्यं पतनक्रियाश्रयः पर्णः कर्ता अत्र पतति इत्यत्र धातुः पतधातुः तत्र धातोः फलं क्रिया च इति अस्माभिः पूर्वं दृष्टं प्रत्येकस्य धातोः अर्थद्वयं प्रथमः अर्थः फलं किं द्वितीयः अर्थः तदफलानुकूलक्रिया का इति अत्र पतधातोः अर्थः किमस्ति पतधातोः अर्थः अत्र अपादान न न न पतधातोः अर्थः कः पतति क्रिया न न न तत्र पुनरेकवारं द्रक्ष्यामः प्रत्येकस्य धातुः अस्ति चेत् तत्र अर्थद्वयं प्रथमः अस्ति फलं किम् इति फलं द्वितीयः अस्ति क्रिया का इति क्रिया तर्हि कीदृशी क्रिया फलानुकूलक्रिया प्रथमम् अस्माकं चिन्तनं किं भवतु अत्र फलं किम् अनेन धातुना फलं किं सिद्ध्यति इति प्रथमं चिन्तयन्तु तदनन्तरं तद् फलानुकूलक्रिया का इति द्वितीयः तर्हि एते अर्थौ प्रत्येकस्य धातोः भवतः एव अर्थद्वयं तर्हि पत इति धातुः इति चिन्तयामः तर्हि पत धातुः तर्हि अत्र प्रश्नः उदेति अत्र अस्य धातोः फलं किं तद् फलानुकूलक्रिया का इति प्रश्नः तर्हि फलं किम् अत्र इति प्रथमः प्रश्नः फलं चलनं पत धातोः यत्र पत धातुः प्रयोगः दृश्यते तत्र स्वस्य भाषया वक्तुं शक्नोति भवती कथं वा वदामः पत धातोः फलं किम् इति रिजल्ट व्हाट इज द रिजल्ट अश्वात् सैनिकः पतति वृक्षात् फलं पतति अत्र अस्मिन् प्रसंगे पतति इति क्रियापदस्य क्रियापदं प्रयुज्यते सेपरेशन् वा सेपरेशन् अपि भवति अन्ततो गत्वा फलं किम् यदा पतनस्य आरम्भः भवति तत्र सेपरेशन् तदेव अस्ति वा पतधातोः अर्थः डेस्टिनेशन् रीच् द ऐ मीन् ड्राप्ड हा तत्र बहूनि कार्याणि भवति खलु सेपरेशन् तत्र आरम्भः भवति तदनन्तरं मध्ये यः स्पेस् अस्ति तत्र चलनं वदतु वा तत्र तस्य सरणं भवति खलु तदनन्तरं अधोभागे भूमिः अस्ति तस्यां भूमौ तस्यां भूमौ फलं पतति तर्हि तया भूम्या सह फलस्य संयोगः भवति सत्यं तया भूम्या सह फलस्य संयोगः भवति तत् अन्ततो गत्वा फलं किं फलं तर्हि अत्र उक्तमस्ति अधोदेशसंयोगरूपं फलम् न तु ऊर्ध्वदेशसंयोगरूपं फलं केवलं देशसंयोगरूपं फलं न अधोदेश पतन यत्र कुत्रापि पतनक्रिया भवति तत्र संयोगरूपफलं देशसंयोगरूपफलम् अधोदेशसंयोगरूपफलं प्रत्येकस्य पदस्य अर्थः अस्ति खलु अत्र एतत् स्पष्टः अधोदेश इत्युक्ते अधोभागे यः देशः अत्र देश इत्युक्ते किम् ग्रौण्ड् दट्स् इट् न तु भारतदेशः तादृशः नास्ति देश इत्युक्ते केवल प्लेस्
स्थानं स्थानम् इति उत्तमं स्थानम् अधोभागे यत् स्थानं सः अधोदेशः तेन सह संयोगः तद्रूपं फलं तर्हि अधोदेशसंयोगरूपं फलं पतधातुः अर्थः स्पष्टं तदनुकूलक्रिया इत्युक्ते किम् अधोदेशसंयोगरूपं फलं भवतु इति अन्तिमं फलमस्ति तर्हि तत्र बह्व्यः क्रियाः भवति खलु न तु केवलं साक्षात् पतनं भवति अधोदेशसंयोगं भवति यथा अहं विवरणस्य प्रयत्नं कृतवान् तत्र पूर्वतः तत्र वृक्षे एव अस्ति फलं साक्षात् ततः निर्गच्छति तत्र मध्यभागे यः अवधिः अस्ति तस्यां सरति किञ्चित् कालानन्तरं भूमौ एव पतति तत्र पतनसमये अपि यदि तत्र तृणानि सन्ति तर्हि पूर्वं तृणानां स्पर्शः भवति तदनन्तरं भूमौ एव साक्षात् पतति एषा सर्वा क्रिया तत्र अन्तर्भूता तस्मात् कारणात् तदनुकूलक्रिया इति उक्तमस्ति नार्मली वी से क्रियापदम् इस् जस्ट् वन् थिङ्ग् तत्र अन्तर्भूताः बह्व्यः क्रियाः सन्ति सर्वासाम् अत्र परिगणना तदनुकूलक्रिया इत्यत्र स्पष्टम् तर्हि तादृशक्रियायाः आश्रयः कः all along throughout the journey आश्रयः कः अस्ति अत्र पर्णम् पर्णं कर्ता हा न तु केवलं पूर्वस्मिन् काले एव इति नास्ति अत्र याः काः अपि क्रियाः भवतु सर्वासां क्रियाणां समानकर्ता अस्ति पर्णम् आरम्भतः अन्तपर्यन्तं याः बह्व्यः क्रियाः अत्र भवन्ति तासां सर्वासाम् आश्रयः केवलं पर्णमेव अतः पतनक्रियाश्रयः कर्ता पर्णम् इति तर्हि अन्य एतत्तु भिन्नः विषयः खलु पर्णं कर्ता तस्मात् प्रथम इति नास्ति किन्तु केवलं पर्णस्य अत्र कर्तृत्वम् अत्र उक्तमस्ति अत्र अस्माकं लक्ष्यं किमस्ति विभागाश्रयः कः वृक्षः तर्हि ध्रुवं वृक्षः तस्मात् अपादानभूतात् तर्हि अतः वृक्षः अपादानम् एतावत्पर्यन्तं किं जातम् अपादानसंज्ञा जाता केवलं वृक्षस्य स्पष्टं तर्हि ध्रुवम् अपादानम् इति सूत्रं विभक्तिविधायकं वा कारकविधायकम् कारकविधायकम् उत्तमम् अनेन सूत्रेण केवलं कस्य अपादानकारकसंज्ञा भवति इति विहितम् अस्ति तस्मात् एतत् सूत्रं कारकविधायकसूत्रम् तदनन्तरम् एतत् प्रीकण्डीशन् यथा तत्र पूर्णं भवति तत्र अपादाने पञ्चमी इति सूत्रं तद्वदति इदानीं मम कार्यं भवतु यस्य सूत्रस्य प्रयोजनं किम् अस्ति यत्र कुत्रापि अपादानसंज्ञा भवति तत्र आगत्य एतत् सूत्रं वदति इदानीं तस्य पदस्य पञ्चमी भवतु तर्हि वृक्षः अपादानं तस्य पदस्य पञ्चमी विभक्तिं भूत्वा वृक्षात् इति पदं सिद्ध्यति रिविजन् अभवत् अस्तु अग्रे सरेम गुरुमहोदय पठतु अस्तु महोदय पापात् जुगुप्सते अधर्मात् विरमति धर्मात् प्रमाद्यति जुगुप्सा विराम प्रमादार्थ नाम उपसंख्यानम् जुगुप्सा विराम प्रमादार्थक धातुभिः योगे जुगुप्सा विषयस्य विराम विषयस्य प्रमाद विषयस्य च अपादानसंज्ञा भवति एतावत् किम् अभवत् तत्र जुगुप्स्ते वा इति किम् और न वार्तिकम् वा इत्युक्ते वा इति वार्तिकम् अत्र किम् 1424 इति सूत्रम् 1424 इति सूत्रम्
एतत् सूत्रं किं वदति? अपादानसंज्ञा यत् ध्रुवं तस्य अपादानसंज्ञा, अपाये सति यत् ध्रुवं यः ध्रुवः तत् अपादानम् इत्येव अनेन सूत्रेण उक्तम्। वार्तिकम् आगत्य किं वदति? उपसङ्ख्यानम् इत्युक्ते अस्यापि अत्र गणना भवतु, न केवलं यत् यः ध्रुवः तस्य अपादानम्, अन्यानि अपि प्रसङ्गानि, अन्ये अपि प्रसङ्गाः सन्ति यत्र अपादानसंज्ञा भवितुम् अर्हति। तर्हि कानि तानि इति अत्र उक्तमस्ति। जुगुप्सा विराम प्रमादार्थक धातुभिः। प्रमादार्थानाम्, जुगुप्सा, उपसङ्ख्याम्। उत्तमम्। अस्तु। जुगुप्सा विराम विराम प्रमादार्थानाम् उपसङ्ख्यानम्। अत्र अर्थ अपि अस्ति मध्ये। तर्हि अत्र पदत्रयं तेषाम् अर्थानाम् उपसङ्ख्यानं भवतु कुत्र? अस्मिन् सूत्रे। उपसङ्ख्यानम् इत्युक्ते अन्तर्गणना, परिगणना भवतु इति वार्तिकं वदति। कुत्र भवतु? अत्र अस्मिन् सूत्रे भवतु। न केवलं ध्रुवमुपादानं, किन्तु जुगुप्सा अर्थानाम् अपादानं, विरामार्थानाम् उपादानं, प्रमादार्थानाम् अपि अपादानम्, एतादृशः अवगमनं भवतु इति एतद्वार्तिकं वदति। When we see this sutram, एतेषामपि तत्र परिगणना भवतु इति एतद्वार्तिकं वदति। जुगुप्सा विराम प्रमादार्थकधातुभिः योगे इत्युक्ते जुगुप्सा विषयस्य, विरामविषयस्य, प्रमादविषयस्य च अपादानसंज्ञा भवति। पठतु अग्रे भवानेव। पापात् जुगुप्सते, अत्र जुगुप्सायाः विषयः पापम्, तस्य अपादानसंज्ञा प्रकृतवार्तिकेन अपादानभूतात् पापात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण। पापात् जुगुप्सते, पापविषये न रमते। कः अर्थः पापात् जुगुप्सते इत्यस्य? तत्स फ्री फ्रॉम पाप। न न न न, अत्र दत्तमस्ति खलु अन्तिमं वाक्यं। न रमते। पापविषये न रमते। रमते, रमते इत्युक्ते मोदते, तत्र सुखं प्राप्नोति, रमते। न रमते, dislikes. Actually jugupsa is disgust, it's even next level. But न रमते, पाप विषये न रमते इत्युक्ते जुगुप्सते, न रमते जुगुप्सते, जुगुप्सते। कस्मिन् विषये सः न जुगुप्सते? पाप विषये। न जुगुप्सते। तर्हि अत्र पठतु पुनरेकवारम्, एकैकं वाक्यम्। अत्र पापात् जुगुप्सते, अत्र जुगुप्सायाः विषयः पापम्, तस्य अपादानसंज्ञा प्रकृतवार्तिकेन प्रकृतवार्तिकेन अपादानभूतात् पापात् पञ्चमी अपादाने पञ्चमी इति सूत्रेण। तर्हि अत्रापि सोपानद्वयं। प्रथमं सोपानं कस्य अपादानकारकसंज्ञा, द्वितीयसोपानं तस्य अपादानभूतात् पञ्चमी विभक्तिः। पञ्चमी भवति। अस्तु अस्तु। एतत्तु सर्वत्र समानता दृश्यते। अपादानभूतात् वृक्षात् पञ्चमी, अपादाने पञ्चमी इति सूत्रेण। अपादानभूतात् किञ्चित् अन्यत् पदं भवतु, अत्र तस्य पञ्चमी, अपादाने पञ्चमी इति सूत्रेण। अत्र न कोऽपि भेदः। केवलं कस्य पदस्य अपादानसंज्ञा इत्यस्य विषये एतद् मुख्यसूत्रं, तदनन्तरम् एतद्वार्तिकम् आगत्य तस्य विस्तारं करोति। प्रथमविस्तारः अत्र उक्तः, जुगुप्सते, जुगुप्सायाः विषयः अस्मिन् वाक्ये पापम्। तर्हि पापात् जुगुप्सते। अन्यत् किमपि उदाहरणं वक्तुं शक्नुवन्ति जुगुप्सते इत्यस्य विषये। चैनीस् भोजनात् जुगुप्सते। चैनीस् भोजनात् जुगुप्सते। तर्हि अत्र जुगुप्सायाः विषयः चैनीस् भोजनम्। अपादानभूतात् चैनीस् भोजनात् पञ्चमी, अपादाने पञ्चमी इति सूत्रेण। तावत्। माधुर्यमस्ति चैनीस् भोजन।
Spicy and good. तर्हि न जुगुप्सते, रमते तत्र। अस्तु, भवान् एव अग्रे पठतु। अधर्मात् विरमति अत्र विरामस्य विषयो धर्मः तस्य अपादानसंज्ञा भवति अपादानभूतात् अधर्मात् पंचमी अपादाने पंचमी इति सूत्रेण अधर्माद्विरमति अधर्मात् विरमति अधर्म विषये न प्रवर्तते इत्यर्थः। स्पष्ट खलु? वाक्यस्य अर्थः अधर्माद् विरमति, तत्र तकारस्य सन्धिं भूत्वा दकारः अधर्माद् विरमति, अर्थः धर्म विषये न प्रवर्तते, धर्म एव प्रवर्तते। धर्म विषये वक्तुं शक्नुमः। अधर्मविषये न प्रवर्तते इत्येव उक्तमस्ति, धर्मविषये प्रवर्तते वा न वा इति उक्तं नास्ति। सटल् अस्ति तत्र। आम् आम्, केवलम् अधर्मविषये न प्रवर्तते, तदपि उत्तममेव। तर्हि अत्र किं सेम् पैटर्न्, विरामस्य विषयः अधर्मः, तस्य अपादानसंज्ञा प्रकृतवार्तिकेन, तस्य अपादानसंज्ञा प्रकृतवार्तिकेन इत्युक्ते प्रकृत इत्युक्ते अत्र गृह्णाति इति सूत्रमेव इदानीं चर्चां कुर्मः। प्रकृत इत्युक्ते यस्य चर्चा अत्र भवति सः विषयः, current topic, in consideration current, प्रकृतवार्तिकेन भवति। अन्तिमम् उदाहरणं, धर्मात् प्रमाद्यति अत्र प्रमादस्य विषयः धर्मः तस्य अपादानसंज्ञा अपादानभूतात् धर्मात् पंचमी अपादाने पंचमी इति सूत्रेण धर्मात् प्रमाद्यति धर्म विषये मुह्यति इत्यर्थः। मुह्यति इत्युक्ते मोक्षं प्राप्नोति वा? तद् सः एकः अर्थः, अत्र तादृशं नास्ति। अत्र मुह्यति इत्युक्ते न गृह्णाति, नेग्लिजेन्स्, प्रमाद्यति इत्युक्ते कर्तव्यं न वा कर्तव्यं मम कापि तस्य विषये तस्य चिन्ता नास्ति मम मनसि इति एतादृशः एटिट्यूड् अस्ति चेत् प्रमाद्यति। प्रमादः इति जानीमः खलु, प्रमादः इति सामान्यतया अपि प्रमादः इत्यस्य किमस्ति, इण्डोलेन्स्, ऐ थिङ्क् नेग्लिजेन्स् is also possible. अस्तु, तर्हि स्पष्टः अर्थः अत्र जुगुप्सा विराम प्रमाद अर्थानाम् उपसंख्यानम् अत्र भवतु इति वार्तिकम् उक्तवान् अत्र। सरेम अग्रे, प्रश्नः? तर्हि अग्रे शैलजा महोदय पठतु। शैलजा भि। चोरात् बिभेति व्याघ्रात् रक्षति भीत्रार्थानां भयहेतुः भयार्थानां प्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात्। चोरात् बिभेति अत्र भयहेतुः चोरः, अतः चोरः अपादानं, चोरात् पंचमी। व्याघ्रात् रक्षति अत्र भयहेतुः व्याघ्रः, अतः व्याघ्रः अपादानं, व्याघ्रात् पंचमी। चोरात् बिभेति चोरेण हेतुना भीतिम् आप्नोति इत्यर्थः। व्याघ्रात् त्रायते व्याघ्रेण हेतुना तत्कृतवध निवृत्त्यै आत्मानं रक्षति इत्यर्थः। तर्हि एतत् सूत्रं कारकविधायकम् उत विभक्तिविधायकम्? कारकविधायकं। कथम्? नो विभक्तिविधायकं। भयहेतुः इति अस्ति तत्र भीत्रार्थानां भयहेतुः इति अस्ति तत्र 25 तत्र एतत् सूत्रं 1424 एतत् सूत्रं कारकसूत्रं, तस्य एव अत्र अनुवृत्तिः भूत्वा न केवलं ध्रुवम् अपादानं
भयहेतुः अपि अपादानम् इति कारकसंज्ञा। कारकमेव अस्ति। हाँ, विभक्ति विधायकम् एकमेव सूत्रम् अपादानं पञ्चमी। by negation. I think that's a simple. She got it right. She got it right, exactly. No need to think further. तर्हि अत्र भयहेतुः अपादानम् इति अनुवृत्तिसहितसूत्रं किं भवति अत्र? भीत्रार्थानां भयहेतुः अपादानम्। तर्हि भीत्रार्थानाम् अत्र किं किं भवति? भीत्रात् न अत्र पदद्वयं भीत्रा अर्थानां तयोः अर्थानां तयोः बहवः अर्थाः भवितुम् अर्हति प्रत्येकस्य। भी इत्युक्ते भयं, त्रा इत्युक्ते त्रायते, रक्षति, तारणम् इति जानीमः खलु। पुत्रः इत्यस्यापि विग्रहवाक्यं वदति केचन, पुम् इति नरकात् त्रायते इति पुत्रः इति। यः पुत्रः सः स्वस्य पितॄणां रक्षणं करोति, पुम् इति नरकात् ते मा गच्छन्तु इति चिन्तनं कृत्वा श्राद्धकार्यं करोति, तस्मात् कारणात् सः पुत्रः। इट्स् आल्सो जाब् डिस्क्रिप्शन्, न तु केवलं टैटल्। जानाति वा पुत्रः इत्यस्य? त्रासते इति भयं जनयति किल महोदय? त्रायते इति रक्षति, त्रासति इति भिन्नधातुः, भयं जनयति। अत्र किमस्ति? रक्षति एव अत्र, रक्षविषये अत्र यः भयं जनयति सः भयं जनयति इत्यतः त्रासते इति रूपम् अस्ति किल? केवलं भयम् इति नास्ति तत्र। मोस्ट् लैक्लि इट् इस् ट्रबल्सम्, आम्, तादृशः सः। त्रास् इति भवति वा इति वा द्रष्टव्यं, किन्तु अत्र तु त्रायते, रक्षणं रक्षति इति। तर्हि अत्र आम् तादृशमस्ति खलु। आम्, तर्हि भी इत्यस्य कुत्र अस्ति धातुपाठ? we can reach धातुपाठ from here or अत्र अस्ति किल? अस्ति महोदय तत्र, अत्रैव। भी बिभेति, सत्यं सत्यं। तत्र कः धातुः? बिभेति वा बिभेति? बिभेति। न लट् लकार एव। बिभेति अस्ति वा बिभेति? भी धातु, सत्यं, बिभेति एव। ईभी भये इति अस्तु, ईभी, ई टु डवः इति अस्ति खलु। ईभी भये टु फियर्, जुहोत्यादि बिभेति इति। तर्हि भी इति प्रथमः धातुः, त्रा इति अन्यः। त्रायते, त्रै इति अस्ति, अस्तु, त्रायते अयमेव धातुः। तर्हि किं किं वदति अत्र? भीत्रार्थानां भयहेतुः, एतेषां च प्रयोगे भयहेतुः भवतु। न तु केवलम् एतेषां, तादृशानाम् अन्येषां धातूनां समानार्थकानां च प्रयोगे भयहेतुः यः अस्ति सः अपादानम्। एतत् पठितवती वा भवती? आं महोदय। सर्वम् एतावत् पर्यन्तम्? तर्हि अस्य विषये कश्चन प्रश्नः? चोरात् बिभेति, अत्र भयहेतुः कः? हेतुः इत्युक्ते किम्? कारणं। सर्वे जानन्ति वा?
अस्तु महोदय। अस्तु प्रादेशिकभाषासु अस्य भिन्नः अर्थः भवितुम् अर्हति मराठीभाषायाम् अस्य भिन्नः अर्थः अस्ति कः हेतुः अर्थः? इत्यस्य प्रयोजनं प्रयोजनम् इति अर्थः अस्ति तत्र न तु कारणं किमर्थं कर्तव्यं सः हेतुः कस्मात् कृतम् इति न अस्तु तर्हि अत्र कारणं भयस्य हेतुः भयस्य कारणं भयहेतुः चोरः अतः चोरः अपादानं तस्मात् पञ्चमी इति एतदपि स्पष्टं रक्षति भयहेतुः व्याघ्रः अत्रापि भयहेतुः अथ व्याघ्रः अपादानं व्याघ्रात् पञ्चमी चोरात् बिभेति व्याघ्रात् त्रायते अयम् आम् अत्र भिन्नः अस्ति व्याघ्रात् त्रायते व्याघ्रेण हेतुना तत्कृत अवधिनिवृत्त्यै आत्मानं रक्षति इत्यर्थः अवधनिवृत्त्यै तत्कृत वधनिवृत्ति क्षम्यताम् कस्य कः अर्थः अस्य पदस्य I think this the choice of words by this author is really good. तत्कृतवध इत्युक्ते तत् इत्युक्ते किं व्याघ्रेण कृत वध निवृत्त्यै आत्मानं रक्षति आत्मानं रक्षति कथं रक्षति शीघ्रं धावति। तर्हि व्याघ्रात् त्रायते कश्चित् अन्यः आगत्य रक्षति खलु अत्र अत्र त्रायते इत्युक्ते स्वयमेव रक्षति इति न शीघ्रं तत्र पलायनं कृत्वा इति न थर्ड पार्टी आम् आम् देयर इज ओनली वन थर्ड पार्टी व्याघ्रात् त्रायते तर्हि कथं सः त्रायते व्याघ्रात् व्याघ्रेण हेतुना तत्कृतवध निवृत्त्यै निवृत्त्यै इति का विभक्तिः चतुर्थी कस्मात् किमर्थं चतुर्थी अत्र तादर्थकचतुर्थी अस्ति खलु फॉर दैट पर्पज तादर्थे चतुर्थी वाच्या फॉर दैट पर्पज आत्मानं रक्षति तत्कृतवध निवृत्त्यै फॉर दैट पर्पज किमस्ति अत्र तत्कृतवध निवृत्ति वधस्य निवृत्तिः निवृत्ति इत्युक्ते निराकरणम् अत्र वधं मा भवतु फॉर दैट पर्पज यत्किमपि करोति सः यत्किमपि करोति तत्र तर्हि व्याघ्रेण हेतुना तत्कृतवधनिवृत्ति इति मा भवतु तर्हि एतादृशं फलं कथं भवितुम् अर्हति अत्र व्याघ्रेण हेतुना तर्हि अत्र भयहेतुः कः व्याघ्रः कस्मात् त्रायते व्याघ्रात् त्रायते अत्र किञ्चित् केवलं यः रक्षणं करोति यस्य रक्षणं भवति तस्य विषये नास्ति इत्यत्र स्पष्टं वा अत्र भयार्थानाम् अथवा त्राणार्थानां भयहेतुः यः तस्य एव अपादानं केवलं त्रा धातोः यदि चिन्तनं वयं कुर्मः तर्हि तत्र यथा भवान् उक्तवान् थर्ड पार्टी इति किञ्चित् अस्ति फर्स्ट पर्सन किञ्चित् अस्ति ईश्वरः मां व्याघ्रात् त्रायते इति वदामि अहम् अत्र ईश्वरः मां व्याघ्रात् त्रायते तर्हि ईश्वरः रक्षणं करोति कस्य रक्षणम् अभवत् मम रक्षणम् अभवत् तर्हि द्वयोः कस्यापि अत्र पञ्चमी न जाता स्पष्टं वा पञ्चमी कस्य अस्यां क्रियायां भयहेतुः यः तस्य अपादानं स्पष्टं So this is a little subtle.
because here there are no third parties here. Chorat bibheti. Atra bhayahetuhu chorah. सह अपादानं तस्य पंचमी इति स्पष्टम् अत्र त्राणार्थानां रक्षति इत्यत्र देयर आर मोर एंटिटीज इन्वॉल्व्ड तर्हि तेषु कस्य अपादानम् अस्मिन् प्रसंगे भयस्य हेतुः यः सः एव अपादानम् अत्रापि स्पष्टं वा अस्तु तर्हि अग्रे स्मिता महोदय प्रायः दृष्टवन्तामपि आं महोदय पठतु तर्हि शिष्यः उपाध्यायात् अधीते आख्यातोपयोगे नियमपूर्वक विद्यास्वीकारे वक्ता अपादानं स्यात् वक्ता इत्युक्ते अध्यापयिता शिष्यः उपाध्यायात् अधीते नियमपूर्वक विद्यायाः स्वीकर्ता शिष्यः अतः शिष्यः कर्ता तस्य अध्यापयिता उपाध्यायः अतः उपाध्यायः अपादानम् उपाध्यायात् पंचमी शिष्यः उपाध्यायादधीते नियमविशेषपूर्वकम् उपाध्यायस्योच्चारणम् अनुच्चारयति इत्यर्थः तर्हि आरम्भे वाक्यस्य अर्थः कः इति अन्तिमे वाक्ये दत्तमस्ति शिष्यः उपाध्यायादधीते इति वाक्यमस्ति तस्य कः अर्थः अत्र शिष्यः उपाध्यायतः अध्ययनं करोति किन्तु अत्र कश्चन विशेषः अस्ति खलु अध्ययनप्रक्रियायाः विषये किञ्चित् सूक्ष्मता अस्ति अत्र तदेव अत्र उक्तमस्ति नियमविशेषपूर्वकम् उपाध्यायस्य उच्चारणं शिष्यः अनुच्चारयति इत्यर्थः उपाध्यायस्य उच्चारणं कीदृशं नियमविशेषपूर्वकं यथोक्तम् अध्यापकेन तथैव शिष्येण तस्य अनुच्चारणम् अपि भवतु अत्र तर्हि नियमविशेषपूर्वकं नियमपूर्वकविद्यायाः स्वीकर्ता शिष्यः not like university talk and somebody understood something तत्र तत्सर्वम् अत्र अन्तर्भूतः अर्थः श्लोकपठनमिव शिक्षकः एकवारं वदति छात्रः द्विवारं वदति गुरुकुले यादृशी व्यवस्था अस्ति तस्यैव अत्र उल्लेखः स्पष्टं वा अर्थः तर्हि आख्यातोपयोगे इत्यस्य पदानि कानि सन्ति एकवारं द्रक्ष्यामः साक्षात् सूत्रे सूत्रपाठः अत्र आख्याता उपयोगे अपादानम् इत्यस्य अनुवृत्तिः उपयोगे इति सप्तमी अत्र विषयसप्तमी प्रायः अत्र न किञ्चित् विशेषः आख्याता प्रतिपादयिता इत्युक्ते यः प्रतिपादनं करोति प्रतिपादनम् इत्युक्ते निरूपणं पाठनम् अध्यापनं प्रतिपादयति अत्र पदधातुः एव अदपि पदधातुः अस्ति तस्यैव रूपम् इति प्रतिपादयति प्रतिपादयिता प्रतिपादनम् इति सामान्यतः दृश्यते अस्माकं शास्त्रेषु एतत् पदं मीन्स् comprehensively teaching with the intent that everything what has been taught is fully understood as is by the student so that this teacher doesn't feel that I have anything retained that the student did not get it 100% knowledge transfer 100% KT okay that is pratipadanam तर्हि आख्याता प्रतिपादयिता
उपयोगः नियमपूर्वकं विद्याग्रहणं प्रायः अत्र मोस्ट लैक्ली विद्याग्रहणं I have to say this is a typo. उपयोगे साध्ये यः आख्याता तत् कारकम् अपादानसंज्ञं भवति उपाध्यायात् अधीते उपाध्यायात् आगमयति अगमयति अत्र किमर्थमस्ति अगमयति भवतु I think there are typos here. अवगमनम् आगमनम् उपयोगे इति किं नटस्य शृणोति there's more here. काष्ठिका सर्वत्र दोषाः सन्ति महोदय। तथा वा आम् नियमपूर्वकविद्यास्वीकार वदतु बहुषु स्थलेषु काशिका दोषाः सन्ति अस्तु काशिका लैन् मध्ये वृत्तौ नियमपूर्वकविद्यास्वीकारे वक्ता प्राक्सन्यः स्यात् इति सिद्धान्तकौमुदी सिद्धान्तकौमुदी is more often referred, so most likely there are less mistakes here. अहं दोषपरिवर्तनं कृतवती सिद्धान्तकौमुदी किन्तु काशिका अनन्तरं करिष्यामि। अस्तु उत्तमं कार्यम् नियमपूर्वकविद्यास्वीकारे वक्ता प्राक्सन्यः स्यात् प्राक्सन्यः इत्युक्ते अपादानं यत् पूर्वम् उक्तमस्ति प्राक् उपाध्यायात् अधीते उपयोगे किं तस्य गाथां शृणोति इति उपयोगः नियमपूर्वकं विद्याग्रहणं तर्हि I think their उपयोगः is also not like normal usage is इति नास्ति उपयोगः इत्यत्र उपयोगः इत्यस्य प्रायः सूक्ष्मार्थः अस्ति अत्र किं दत्तमस्ति नियमपूर्वकविद्यास्वीकारः उपयोगः आमामाम् अत्रैव दत्तं खलु तर्हि अख्याता इति प्रतिपादयिता इति स्पष्टं ख्या धातुः अस्ति ख्याति आख्याता व्याख्यानम् इति श्रुतं खलु व्याख्यानम् इत्युक्ते टाक् लेक्चर् टाक् सः एव धातुः तर्हि अत्र आख्याता इति दत्तमस्ति इत्युक्ते प्रतिपादयिता टीचर् गुरुः उपयोगः इत्यत्र एतादृशः अर्थः अस्ति नियमपूर्वकविद्यास्वीकारः उपयोगः so these are some traditional terms with more meaning associated with that I think परम्परया तस्य तादृश अर्थः इदानीं प्रायः नास्ति लौकिकभाषायां किन्तु उपयोगः इत्यस्य अर्थः अत्र नियमपूर्वकविद्यास्वीकारः विद्यास्वीकारे नियमपूर्वकविद्यास्वीकारे उपयोगे वक्ता प्रतिपादयता तस्य अपादानसंज्ञा स्पष्टं वा अत्र भवतां मनसि प्रश्नः भवितुमर्हति खलु आख्याता उपयोगे इति दत्तमस्ति नियमपूर्वकविद्यास्वीकारे इति अर्थः कस्मात् पदात् तर्हि उपयोगे इत्यस्मात् पदात् उपयोगे नियमपूर्वकविद्यास्वीकारे आख्याता वक्ता तस्य अपादानम् एतत्तु अनुवृत्तिः अस्ति अस्य तु स्पष्टं वा तर्हि नियमपूर्वकविद्यास्वीकारे इति किमर्थम् उक्तमस्ति अत्र तर्हि अत्र प्रत्युदाहरणमपि अस्ति so this is a style of commentaries so what is done in many places is for example if you are reading some of this on your own this might come handy just look at this sentence siddhanta kaumudi iti asti kim vadati niyamapurvakavidyasvikare vakta praksanya syat iti sutrasya arthah तर्हि अत्र वयं जानीमः नियमपूर्वकविद्यास्वीकारे उपयोगे वक्ता आख्याता तस्य किं प्राक्सन्यः प्राक्सन्यः अपादानम् इत्यस्य संज्ञा पूर्वमेव अभवत् खलु पूर्वस्मिन् सूत्रे तर्हि वक्ता प्राक्सन्यः भवतु प्राक्सन्यः इत्युक्ते the one which is given that title यस्य संज्ञा सः संज्ञः संज्ञा is giving title यस्य संज्ञां भवति सः संज्ञः संज्ञकः संज्ञः समानार्थकः संज्ञी अपि अस्ति किल महोदय भवेत् प्रायः तर्हि प्राक्सन्यः अत्र कः वक्ता
भवतु। उदाहरणमत्र दत्तम्, उपाध्यायात् अधीते। तर्हि अत्र प्रश्नः भवितुमर्हति, उपयोगे किं केवलम् आख्याता इति किमर्थं नास्ति? आख्याता अपादानं किमर्थं न दत्तम्? उपयोगे किं? तस्य प्रत्युदाहरणं मीन्स् दिस् अपोजिट् मीनिङ्ग् इस् गिवन्। गाथां शृणोति। गाथां शृणोति इत्युक्ते गाथा इस् वाट्? Story. Story. So if you're learning story, there also you're capturing knowledge, but that's not adhite over here. तत्र अपादानसंज्ञा न भवति। स्पष्टम्? Mahoday, one observation. When I refer back to this Sutrani, and where the actual one line meaning is not given, or Sampurna Sutram and the Sutrartham is not given, like in this case, you go to Siddhant Kaumudi, you find you learn, you really cannot learn anything from there unless until you are a scholar. You mean if you do not have this directly going there is difficult? It is very difficult. Correct. You need to be a Sanskrit scholar to understand what is in Siddhant Kaumudi. So most Vyakarana schools, they learn Siddhanta Kaumudi. Actually, Laghu Siddhanta Kaumudi, not just Siddhanta Kaumudi. This itself is a big work. So Laghu Siddhanta Kaumudi, as you say, over here even this sutram is not included. Select material from Siddhanta Kaumudi is Laghu Siddhanta Kaumudi. That is what is traditionally learned step by step. In that process, then you get a glimpse of how to understand Siddhanta Kaumudi. And if you're until here, then everything else also will start making sense. Okay. So one question I have for you, Mahoday. Pushpa Dikshit, she says that her method of teaching Sanskrit Vyakaran is far superior to what is it, Siddhant Kaumudi or Laghu Siddhant Kaumudi, because she makes it very easy for somebody to learn Sanskrit grammar in like 5 or 6 months. Yep. Just taking up, the basic prakrutis Right. from Ashtadhyayi. Yes. Yep. Yes, there are those differences. So we can talk about that some other time in detail. But fundamentally, what is done is the source of all of them is Ashtadhyayi. Right. That is, there is no question about that. Single source of truth is Ashtadhyayi and Patanjali Bhashyam. Maharshi Patanjali, he wrote commentary on Ashtadhyayi. And those two are considered as source. If you have a doubt in Ashtadhyayi, look into Patanjali Mahabhashyam. And that is the only place to clarify. Right? Now then later, Siddhanta Kaumudi Karha, what he did is, he took different topics, Prakaranam. So now let's look at Vibhakti Prakaranam. Let's look at Karaka Prakaranam. And then in that Prakaranam, whatever sutras you need, those are brought in, those are described. Okay. So given topical disposition, and through that he has covered the whole body of Ashtadhyayi, I'm fairly sure. Now in that what happened was, like if you think about Dhatu Kriyapada Rupani, Tiganta Prakaranam Yadi Prakshamaha, over there then he went, okay, Bhuadiganaha, then Bhuadigane, whatever are there, then those are dealt with. Then the second Gana. But if you look at it now, there are these 4 Ganas, Sarvadhatuka. There is so much similarity. Once you grasp that, you got hold of all the 4 Ganas. Yes. Within them, you got good hold of the 4 or 5 Lakaras. And that is 90% of knowledge you need. Yes. Right? So that's Pushpa Dikshit's approach. Yeah, that's what she challenges, that you don't have to memorize everything for correct Vadigan with all the lakaras and sit and memorize them. You just follow some steps, the similarities, pick them up, and you are on your way. Right. But this debate is important for those who are going through either of these end to end, frankly speaking. For people like you and me, I think whatever works, whatever helps. Right. So you look up Pushpa Dikshit and you look up Siddhanta Kaumudi, gather bits and pieces, and then the mental map starts shaping up. But there is that debate out there. Yep. Astu. Tarhi, prayah
एतावत्पर्यन्तं पठितम्। अन्तिमः परिच्छेदः। अस्य विषये कश्चन प्रश्नः? एतत् स्पष्टं खलु? उपाध्यायात् अधीते अत्र उपयोगे इत्यनेन नियमपूर्वकविद्यास्वीकारः इति अर्थः उक्तः। आख्याता इति अप्रतिपादयिता, अध्यापयिता इति अध्यापयिता वक्ता। तर्हि अत्र पञ्चमी कस्य? आख्याता, अपादानं प्रथमः, तदनन्तरं तस्य पञ्चमी। विद्यामहोदय पठति वा अन्तिमः? महोदय, तन्तुभ्यः पटो भवति। जनिकर्तुः प्रकृतिः। जायमानस्य हेतुः अपादानं स्यात्। तन्तुभ्यः पटो भवति। अत्र जायमानः पटः, तस्य हेतुः तन्तवः, अतः तन्तवः अपादानं, ततो पञ्चमी। तन्तुभ्यः पटो भवति, तन्तुभ्यः पटो जायते इत्यर्थः। तर्हि कः अर्थः? अन्तिमे वाक्ये अर्थः दत्तं खलु? तं दृष्ट्वा चिन्तयितुं शक्नुमः। वाक्यस्य कः अर्थः? तन्तुभ्यः पटोः निर्माणं भवति इति अर्थः। तन्तु नाम किं? तन्तुः नाम किं? पटः नाम किं? तन्तुः इत्युक्ते फैबर्, यान्। पटुः इत्युक्ते पीस् आफ् क्लात्। पटः क्लात् मैट् इति चिन्तयितुं शक्नुमः। कटः इस् मैट्, बट् पटः इस् मोस्ट्लि, यु रैट्, प्राब्लि पटः, I think normally it is used as something that you lay on the ground. Cloth, but not any cloth. I think it's the cloth to be used to sit on. Fabric? But fabric is more generic, right? Now this is not the greatest source, but let's see what this. Monier Williams मध्ये अस्ति a painted piece of cloth. Painted piece of. A narrow piece of cloth, the hem or edge of a garment, the curtain of a stage, thatch or roof. Here also it is piece of cloth. Right. A painted piece of cloth, or a blanket or a garment, woven cloth. अमरकोशे अपि सुचेलकः, garment, I think decorative, something that's of certain value. हिंदी भाषायाम् अच्छा कपड़ा इति दत्तमस्ति अत्र। अस्तु, तर्हि तादृश अर्थः। तर्हि अत्र किं जायते? किं भवति अत्र? जनीकर्तुः प्रकृतिः। अत्र सूत्रस्य यः अर्थः दत्तः अस्ति, तं दृष्ट्वा कस्य पदस्य कः अर्थः इति ऊहां कर्तुं शक्नुमः खलु? अपादानं स्यात् इत्यस्य अनुवृत्तिः वयं जानीमः। यथा पूर्वमपि पूर्वस्मिन् सूत्रे अपि आख्याता उपयोगे इति सूत्रे पदद्वयं, तस्य अर्थः अत्र दत्तः अस्ति। अपादानं स्यात् इति अनुवृत्तिः अस्ति 1425, तत्र अपादानं तस्य अनुवृत्तिः। तर्हि अत्रापि पदद्वयं, सूत्रे पदद्वयं, कस्य पदस्य कः अर्थः? आख्याता वक्ता उपयोगे नियमपूर्वकविद्या स्वीकारे। तथैव अत्रापि प्रयत्नं करोतु। जनीकर्तुः प्रकृतिः। जायमानस्य हेतुः अपादानं स्यात्। जायमानः, जनीकर्तुः इति जायमानः। जायमानस्य षष्टिः। प्रकृतिः हेतुः। तावदेव, सः एव अर्थः। प्रकृतिः इत्युक्ते अत्र हेतुः। So these are some technical or traditional terms इति वक्तुं शक्नुमः। प्रकृतिः इत्यस्य अर्थः हेतुः, कारणं। कस्य? जायमानस्य, यद् जातं तस्य। जनिकर्तुः जायमानस्य। किं जातम् अत्र अस्मिन् उदाहरणे? तन्तुभ्यः पटः भवति। जायमानः कः? जायमानः पटः। तस्य कारणं, हेतुः? हेतुः अस्ति तन्तवः। अतः तन्तवः अपादानम्।
किमर्थं जनिकर्तुः प्रकृतिः अपादानं तर्हि प्रकृतिः अपादानं प्रथमविभक्तिपदं किमत्र प्रकृतिः प्रकृतिः अस्मिन् सूत्रे अख्याता अस्मिन् सूत्रे भयहेतुः खलु तेषाम् अपादानम् इति प्रथमाविभक्तिः प्रथमे सूत्रे उक्तमस्ति ध्रुवम् अपाये अपादानम् अस्मिन् सूत्रे अपाये इति सप्तम्यन्तं ध्रुवम् अपादानम् इति संज्ञासूत्रम् एतत् अपादानं ध्रुवम् इत्यस्य अत्र भयहेतुः प्रथमाविभक्त्यन्तं भयहेतुः अपादानम् अख्याता अपादानं प्रकृतिः अपादानं तर्हि जनिकर्तुः अपादानसंज्ञा न भवति जनिकर्ता अपादानम् इति नास्ति प्रकृतिः अपादानं भवति उत्तमं तावदेव तस्य हेतुः तन्तवः अतः तन्तवः अपादानं ततः पञ्चमी स्पष्टम् तर्हि अत्र एकः प्रश्नः अस्ति तन्तुभ्यः पटः जायते अत्र किमर्थम् अस्य सूत्रस्य प्रवृत्तिः न भवति अपाये अपादानं तन्तवः सन्ति पटं जायते खलु पटस्य निर्माणम् अभवत् अपादानम् अस्ति वा नास्ति अपायः अस्ति वा नास्ति अत्र कुत्र महोदय वृक्षात् पर्णं पतति वा अत्र अस्ति तन्तुभ्यः पटः इति उदाहरणे सति अस्य सूत्रस्य प्रसक्तिः किमर्थं न भवति इति प्रश्नः if there is a body of tantavah from there I created a patah separation asti atrapi आम् किन्तु ध्रुवं नास्ति तत्र परिवर्तनम् अभवत् सः एव विषयः अत्र उपादानकारणमिति किञ्चित् अस्ति अस्माकं शास्त्रे यथा भवती उक्तवती तन्तवः सन्ति तेषु तन्तुषु केषाञ्चित् उपयोगेन पटस्य निर्माणं भवति सो देयर इज अ ट्रांसफॉर्मेशन अत्र किं भवति विभागाश्रय भिन्नः यस्य विभागः जातः सः भिन्नः so therefore that doesn't apply over here so where this becomes important is see when we study other darshana shastras and all many of them reference grammar also as a pramanam so there's a lot of interlinkages they draw so when they say that brahmanah jagat nirmanam bhavati ब्रह्मणः जगत् निर्माणं भवति इत्युक्ते ब्रह्मा अस्ति जगत् निर्माणं भवति so over there are we saying जनिकर्तुः प्रकृतिः or ध्रुवोपादाय अपादानं ध्रुवं सः एव ईश्वरः अत्र इदानीमपि प्रकृतिरूपो अस्माकं पुरतः अस्ति वा न वा इति प्रश्नः अस्ति so over there विशिष्टद्वैतं will be say something Advaita will say something, it will become very interesting. I'm just touching upon that topic. But over here it's clear, right? Yat phalam asti, tat phalam yat karanam asti, tat karanam karye eva asti. Karyam kim itra patah. Karanam kim tantavah. Karanam karye sakshat parinamati atra. कारणस्य परिवर्तनं भूत्वा कार्यस्य निर्माणं भवति स्पष्टं वा एतद् वाक्यं कारणं तन्तवः तस्य परिवर्तनं भूत्वा कार्यं पटः तस्य निर्माणं भवति तत्रैव जनिकर्तुः प्रकृतिः इत्यस्य सूत्रस्य प्रसक्तिः if this one remains apart and this one gets created somehow because of its effect like take another example कुलालः इति कुम्भकारः घटं निर्मायति तत्र किं भवति कुम्भकारात् घटः भवति इति वदामः वा think about over here जनिकर्तुः प्रकृतिः जायमानः घटः कस्मात् जायमानः कुम्भकारः अस्ति सः एव तस्य निर्माणं करोति तर्हि तत्र कुम्भकारात् घटः भवति इति वदामि चेत् कः दोषः कुम्भकारः ध्रुवम् अस्ति सः किमपि परिवर्तनं न प्राप्नोति ध्रुवम् अस्ति चेत् अस्य सूत्रस्य प्रवृत्ति
स्पष्टं वा? तर्हि अत्र यथा भवत्याः चिन्तनं किमस्ति, कुम्भकारस्य परिवर्तनं न भवति घटे। तर्हि अस्माकं शास्त्रे कारणं द्विविधम्, उपादानकारणं, निमित्तकारणं। निमित्तकारणम् इत्युक्ते सः कार्यं कारयति, यथा कुम्भकारः घटस्य निर्माणं कारयति, तत् निमित्तकारणं, कार्यस्य निमित्तकारणं कुम्भकारः। किन्तु मृत् इत्युक्ते what do you say, क्ले, मड्, क्ले। मड्, तर्हि मृदः घटः भवति, मृदः घटः भवति, because that is upadana karanam, it becomes transformed. In those cases janikartuh prakritiः। स्पष्टं? सूक्ष्मः भेदः तत्र। स्पष्टं वा? अस्तु, तर्हि स्थगयामः अत्र। अग्रिमायां कक्षायाम् उपपदपञ्चमी विषये पठिष्यामः। अस्ति वा कश्चन प्रश्नः? नो चेत् स्थगयितुं शक्नुमः। तर्हि अन्तिमां प्रार्थनां करोतु कृपया। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओम, नमः सर्वेभ्यः, धन्यवादाः। हरि ओम, धन्यवाद। धन्यवादाः। धन्यवादः।